श्री स्वामी समर्थ. जय जय स्वामी समर्थ. अधिक मासामध्ये पुरुषोत्तम भगवान यांची कृपादृष्टी प्राप्त करण्यासाठी या श्रीकृष्ण महामंत्राचं दररोज पठण श्रवण अवश्य करा. या मंत्राचा अर्थ असा आहे, गोवर्धन पर्वत उचलणारे, गायींचे पालन करणारे, गोपिकांचे प्रिय, शत्रूंचा नाश करणारे आणि जगाचे रक्षण करते भगवान विष्णू आणि श्री राधाकृष्णाला माझा नमस्कार असो. चला मंत्र पठन करूया. गोवर्धनधरं वंदे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते. गोवर्धनधरं वंदे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते. गोवर्धनधरं वंदे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते. गोवर्धनधरं वंदे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते. गोवर्धनधरं वंदे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते. गोवर्धनधरं वंदे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते. गोवर्धनधरं वंदे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते. गोवर्धनधरं वंदे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते. गोवर्धनधरं वंदे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते. गोवर्धनधरं वंदे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते. गोवर्धनधरं वंदे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते. गोवर्धनधरं वंदे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते. गोवर्धनधरं वंदे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते. गोवर्धनधरं वंदे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते. गोवर्धनधरं वंदे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते. गोवर्धनधरं वंदे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते. गोवर्धनधरं वंदे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते. गोवर्धनधरं वंदे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते. गोवर्धनधरं वंदे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते. गोवर्धनधरं वंदे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते. गोवर्धनधरं वंदे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते. गोवर्धनधरं वंदे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते. गोवर्धनधरं वंदे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते. गोवर्धनधरं वंदे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते. गोवर्धनधरं वंदे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे। गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे। गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे। गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं विष्णुं जिष्णुं जगन्नाथं राधाकृष्णं नमोऽस्तु ते। गोवर्धनधरं वन्दे गोपालं गोपीवल्लभं।